ராம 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 ராம் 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 ராம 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 ராம். श्री राम नाम संकीर्तन की जय. गोपिका जीवन स्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम हर हर नम पार्वती पदे हर हर महादेवा सिद्धिविनायक स्वामी की जय. आंजनेय स्वामी की जय. सदगुरु महाराज की जय. सकल साल मंडली की जय. श्री प्रेमेंद्र सदगुरु महाराज की जय. ब्रह्मश्री सुंदर कुमार स्वामी की जय. प्रह्लाद नारद पराशर पुंडरीक व्यास अंबरीश शुभसौनक भीष्मताल्प्यान रुक्मांगद अर्जुन वसिष्ठ विभीषणादीन पुण्यानिमान परम बाहुवदान स्मरामि. सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः. ஸ்ரீமத் பாகவதத்தில் மூலப்பாராயணம் பண்ணலாம் அப்படின்னு ஒரு ஆசை. சரி, தியான ஸ்லோகம் சொல்லிட்டு மூலப்பாராயணம் பண்ணலாம். ஃபஸ்ட்டு பாகவத மகாத்மியம் பாராயணம் பண்ணலாம். அடுத்தது பாகவதம். சரி, ராம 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 தியான ஸ்லோகம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ நாராயணாய. ஓம் நமோ நாராயணாய. ஓம் நமோ நாராயணாய. शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. बाह्ये सत्यः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्यः स्युः तं नमामि गजाननं. द्वौर्भिर्युक्ता चतुर्भिः स्फटिकमणिम् अयमक्षमालां तदान हस्ते नैकेन पद्मं स्थितमपि चषकं पुस्तकं चावरेण भासा कुन्तेन्तु शङ्खस्फटिकमणिनिभा भासमान असमान सामे वाक्देवदेयं निवसतु वदने सर्वदा सुप्रसन्ना. कूजन्तं राम रामेति मधुरं मधुराक्षरमारुह्य कविताशाखामन्ते वाल्मीकिकोकिलम्. जन्मात्यस्य यदो अन्वयात् इतरतश्च अत्येष अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजोवारि मृदां यदा विनिमयः यत्र त्रिसर्गामृषा धाम्ना स्वेन सदा निरस्तकुहुकं सत्यं परं धीमहि धर्मप्रोजितकैतवो अत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिरीश्वरः सत्यो हृदि अवरुध्यते अत्र यदिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्कलितं फलं सुखमुखाद् अमृतत्रपसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका बुपिबाबुगाः यं प्रव्रजन्तमनुभेदमभेदकृत्यं त्वयि वायनो विरहकादर आजुहाव. पुत्रेति तन्मयतया तरवोऽभिनेदुः तं व्याससूनुम् उपयामि गुरुमुनिनां. पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानुतस्मि. यं प्रव्रजन्तम् अनुभेदम् अभेदकृत्यं त्वयि वायुनो विरहकातर आजुहाव. पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानुतस्मि. यस्मानुभावम् अखिलश्रुतिसारम् एकम् अध्यात्मदीपम् अदितितीर्षतां तमोन्तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुम् उपयामि गुरुमुनिनां. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्. कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः. नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं. गोपिका जीवनस्मरणं गोविन्द गोविन्द. जय जानिकान्तस्मरणं जय जय राम राम. आंजनेय स्वामी की जय. ஸ்ரீயப்பதியான சீதாராமுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய இந்த சப்தாக யக்ஞம் ஸ்ரீமத் பாகவதத்தில் பாகவத மகாத்மியம் நம்ம இப்போ பாராயணம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவத மகாத்மியம். कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं
கிருஷ்ணம் தொய்பாயனம் வந்தே கிருஷ்ணம் வந்தே பிரதாசுதம். பாகவத மகாத்மியம் பத்ம புராணத்தில் சொல்லப்பட்டிருக்கிறது. அதில் பிரதம அத்தியாயம் பார்க்கலாம். அத பிரதமோத்தியாய சச்சிதானந்தரூபாய விஸ்வோத்பத்தியாதி ஹேதவே தாபத்ரய விநாசாய ஸ்ரீகிருஷ்ணாய வயம் நமः. யம் பிரவ்ரஜந்தமனுபேதமபேதகிருத்யம் வைபாயனோ விரஹ காதர ஆஜுஹாவ புத்ரேதி தன்மயதயா தரவோ விநேதுஹு தம் சர்வபூதஹிருதயம் முனிம் ஆனதோஸ்மி நைமிஷே சூதமாசீனம் அபிவாத்ய மகாமதிம் கதாமிருதரசாஸ்பாத குஷலः சௌனः பிரவீத். शौणुवाच अज्ञानत्वान्तवित्वं सकोटिसूर्यसमप्रभ सुदाख्याहि कदासारं मम कर्णरसायनं भक्तिज्ञानविरागाप्तो विवेको वर्तते महान् मायामोहनिरासश्च वैष्णविः क्रियते कदम् इह घोरे खलु प्रायो जीवश्चासुरतां गतः क्लेश आक्रान्तस्य तस्यैव शोधने किं परायणं श्रेयसां यत् भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तत्त्वदाधुना चिन्तामणिर्लोकसुखं सुरतृः स्वर्गसम्पदं प्रयच्छति गुरुप्रीतः वैकुण्ठं योहि दुर्लभं. सुदोवाच प्रीतिशौणुकचित्तेदे ह्यदो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्तियोगवर्तनं यश्च कृष्णसन्तोषहेतुकं तदहं ते अभिदास्यामि सावधानतया शृणु. कालव्यालमुखक्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं खलु कीरेण भाषितं एतस्मात् अपरं किञ्चित् मनशुद्ध्येन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्. परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कदा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमां ये वम्पिनिमये चादे सुधाराज्ञा प्रवीयतां प्रपश्यामो वयं सर्वे श्रीमद्भागवतामृतं क्व सुधा क्व कदा लोके क्व काच क्व मणिर्महान् ब्रह्मरादो विचार्यैवं तदा देवान् जहासः अभक्तांस्तांश्च विज्ञाय न तदौ स कदामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभां राज्ञो मोक्षं तदा वीक्ष्य पुरा दादापि विस्मितः सत्यलोके तुलां बद्ध्वात् तोडयत् साधनाञ्जः लघुन्यन्यानि जातानि गौरवेण इदं महत्. तदा ऋषिगणा सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सत्यः वैकुण्ठफलदायकं शब्दाहेन श्रुतं चैतत् सर्वदा मुक्तिदायकं सनकात्यैः पुरा प्रोक्तं नारदाय दयापरिः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा शब्दः श्रवणविधिः कुमारैस्तस्य भाषितः. शौनकोवाच लोकविग्रहमुक्तस्य नारदस्य अस्तरस्य च विधिश्रवे कुतप्रीतिः संयोगः कुत्र दैत्सः. सुदुवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं शुगेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारो ऋषयो अमलाः सत्सङ्गार्थं समायात तत्र नारदं कुमारावचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्ता दुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव. इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं. नारदोवाच अहं तु पृथिवीं यादो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्य कुत्रचित् चर्म मनसन्तोषकारकं कलिना अधर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तपःशौचं दयादानं न विद्यते उदरं वरिणो जीवा वराहा कूटभाषिणः मन्तासु मन्दमतयः मन्दवाक्या हि उपद्रुताः पाखण्डनिरता सन्तो विरक्ता सपरिग्रहाः तरुणी प्रबुधा गेहे श्यालको बुद्धिदायकः कन्या विक्रयिनो लोपात् दम्पतीनां च कल्कणम् आश्रमा यवनैरुत्ताः तीर्थानि सरितस्तथा देवता यतनान्यत्र दुष्टनष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानि सत्कुर्यो नरः कलिदाव अनलेनाद्य साधनं भस्मतां कथम् अट्टशूला जनपदाः शिवशूला द्विजादयः कलिदाव
कलिदाबाणलेन हत्य साधनं भस्मदां गतम् अट्टशूलाचलपदाः शिवशूलाद्विजादयः कामिन्यकेशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलयदोषन् पर्यटन् अवनिम् अहं यामनं तडमापन्नः यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्ण खिन्नमानसा वृत्तौ पतितौ पार्श्वे विश्वसन्तो अचेतनं शुश्रूषन्ति प्रबोधन्ति रुदीच्य तयोः पुरः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विद्यमानसदस्त्रीभिः बोध्यमाण मुहुर्मुहुः दृष्ट्वा दूरात् कतः सोऽहं कौതുकेन ततन्तिकं मां दृष्ट्वा च उत्थिता बाला विह्वल च प्रवित्वचः बालोवाच भो साधु क्षणं दिष्ट मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वदा अगहरं परं बहुधा तपवाक्येन दुःखशान्तिर्भविष्यति यदा वाक्यं भवेत् भूरि भवदो दर्शनं तदा नारदोवाच आसित्वं काव्यमोचेम नार्या का पद्मलोचनाः पददेवि सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिधिख्यात इमौ मे तनयो मधु ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गात्य सरितश्चेम मत्सेवार्थं समागतः तदापि न च मे श्रेयः सेविधाया सुरैरपि इदानीं शृणु मत्वार्तं सचित्तस्त्वं तपोदन वार्ता मे विददाप्यस्ति तां श्रुत्वा सुगमावह उद्बन्ना द्रविडे साहं वृत्तिं कर्णाटके कदा क्वचिन् महाराष्ट्रे गुज्जरे जीर्णतां कदा तत्र घोरखलेर्व्योहात् पाखण्डे खण्डिताङ्गगा दुर्बलाहं चिरं यादा पुत्राभ्यं सहमन्दतां वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जादाहं युवती सम्यक् प्रेष्ठरूपात् साम्प्रतम् इमौ तु सहितावत्र सुदौम्य क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरडत्वं समायादो देन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुदौ वृत्तौ इमौ कुतः त्रयाणां सहचारित्वात् वैपरीत्यं कुतस्थितं घटते जरडा मादा तरुणौ तनया विधि अधशोचामि चात्मानं विस्मयाविष्टमानसा पदयोः निधे धीमन् कारणं चात्र किं भवेत् नारदोवाच ज्ञानेनात्मनि पश्यामि सर्वमेतद्दवानके न विषादस्त्वया कार्यो हरिशब्दे करिष्यति सुदुवाच क्षणमात्रेण तज्ञात्वा वाक्यमोचे मुनीश्वरः नारदोवाच शृणुष्वा बाले युगोऽयं दारुणकलिः तेन लुप्त सदाचारो योर्गमार्गस्तपांसि च जना अहासुरायन्ते शाट्यदुष्कर्मकारिणः यः सन्तो विषीदन्ति प्रहृष्यन्ति हि असाधवः तत्ते धैर्यं तु यो धीमान् स धीरपण्डितो अथवा अस्पृश्य अनवलोक्येयं शेषभारघरीधर वर्षे क्रमज्जात मङ्गलं नाभिदृश्यते नत्वामपि सुधैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षिता अनुरागान्तिर्जज्जलत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नव धन्यं वृन्दावनं देन भक्तिनृत्यति यत्र च अत्रैव ग्राहका भावान् न जरामपि मुञ्चत किञ्चित् आत्मसुखेनेह प्रसुप्तिर्मन्यते अनयोः भक्तिर्वाच कथं परीक्षिता राज्ञा स्थापितो हसचि कलिः प्रवृत्ते तु खलु सर्वसारः कुत्र गतो महान् करुणापरेण हरिणा अभ्यधर्म कथमीक्ष्यते इमं मे संशयं चिन्ते त्वत्वाचा सुखितास्म्यहं नारदोवाच यदि पृष्टस्त्वया बाले प्रेमदर्शवनं कुरु सर्वं वक्ष्यामि देवत्रं कस्मलं देहमिष्यति यदा मुहुन्त भगवान् श्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायाधः सर्वसाधनबाधकः दुष्टो दिग्विजये राज्ञा दीनवश्चरणं गतः न मया मारणीयो अयं सारङ्ग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् खलु केशविकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारणीरसं विष्णुराधस्थापितवान् कलिजानां सुखाय च कुकर्माचरणात्सारः सर्वतो निर्गतो अधुना पदार्था संस्थिता भूमौ बीजहीना स्तुषा यदा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता खनलोपेन कदा सारस्ततो गतः अच्युक्रभूरिकर्माणो नास्तिकारौरवाचनः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभ तृष्णाव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपस्सारस्ततो गतः मनसश्च अजयालोभात् तम्बात् पाखण्डसंशयात् सहस्रनाप्यसनाश्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्षा मुक्तिसाधने न हि वैष्णवदा कुत्र सम्प्रदाय पुरत्सरा एवं प्रलयतां प्राप्तो
वस्तुसारस्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अधस्तु पुण्डरीकाक्षः सकते निकटे स्थितः सुदोवाच यदि तद्वचनं श्रुत्वा तस्मयं परमं कदा भक्तिरुच वचो भूयः श्रूयतां तश्च शौनक भक्तिरुवाच सुरक्षित्वं हि धन्योऽसि मद्वाक्येन समागतः साधनं दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायादवस्ते वचनरचनं एकं केवलं च आहलीय ध्रुवपदमपि यादो यत्कृपादो ध्रुव अयं सकलकुशलपात्रं ब्रह्मपुत्रं नदास्मि। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। श्रीहरे नमः। श्री नमः। गोपिका जीवनस्मरण गोविंद गोविंद। जय जानिकान्तस्मरण जय जय राम राम। आंजनेय स्वामी की जय। अथ द्वितीयोऽध्यायः। नारदोवाच तदा केदयसे बाले अहो चिंता दुराहतं श्रीकृष्णचरणाम्बुजं स्मर दुःखं गमिष्यति श्रीकृष्णचरणाम्बुजं स्मर दुःखं गमिष्यति द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णक्वाविनो गतः त्वं तु भक्तिप्रियादस्य सततं प्राणदोऽधिकां त्वयाहुतस्तु भगवान् यादिने च गृहेष्वपि सत्यादित्रयुगे बोधो वैराग्यो मुक्तिसाधको खलुति केवला भक्तिः ब्रह्मसायुज्यकारिणी इति निश्चित्य चित्रोपः सत्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां बद्धाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदा आज्ञापयत् कृष्णो मद्भक्तां पोषयेति च अङ्गीकृतं त्वया तत्त्वे प्रसन्ना अभूत् हरिस्तदा मुक्तिं दासीं ततो दुःख्यं ज्ञानवैराग्यकाविमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमभक्तविभोषाय छायारूपं त्वया कृतम् मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गतावपि तदादित्वापरस्यान्तं महानन्तेन संस्थिता खलो मुक्तिः क्षयं प्राप्ता पाखण्डमयपीडिता तदाक्तिया गता शीघ्रं वैकुण्ठं पुनरेव सा स्वदा त्वयापि छात्रैव मुक्तिरायादियादि च पुत्रीकृत्य त्वयैमौ च पार्श्वे तस्यैव रक्षितौ उपेक्षाद खलो मन्तो वृत्तौ जादौ सुधौ दव तदापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहं करुणासदृशं कोऽपि युगो नास्ति वरानने कलिनासदृशः कोऽपि युगो नास्ति वरानने तस्मिन् स्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मान् पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये त्वदन्वितास्तु ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी अदे पश्यन्ति कीनाशं स्वप्ने अप्यामलमूर्तयः न प्रेदो न पिशाचो वा राक्षसो वा असुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत् न दवोभिर्न वेदश्च न ज्ञानेनापि कर्मणा हरिः सात्विते भक्त्या प्रमाणं तत्र गोपिकाः नृणां जन्म सहस्रेण भक्तुर्प्रीतिः चायते खलो भक्तिः भक्त्या कृष्णपुरस्थितः भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्तकः अलं प्रदेर् अलं तीर्थैः अलं योगैरलं मखैः अलं ज्ञानकथालाभैः भक्तिर्यैकैव मुक्तिदा सुदोवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्यसा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिर्वाच अहो नारद तन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपारुणा त्वया सोदो मद्बाधात् वंसिताक्षणात् पुत्रयश्चेतना नास्ति ततो बोधय सुदोवाच तस्यावशात् समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्शयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रभुत्यतां शीघ्रं हरे वैराग्य प्रभुत्यतां वेदान्तघोषश्च गीतापाडिर्मुहुर्मुहुः बोध्यमाणौ तदा तेन कथञ्चित् उत्थितौ बलात् नेत्र अनवलोकन्तौ जृम्बन्तौ सालसावुभौ भगवत्पठितौ प्रायः शुष्ककाष्ठसमाङ्गौ शुष्कामोदौ निरीक्ष्यैव पुनस्वापपरायणौ ऋषिश्चिन्ताबलो जातः किं विधेयं मयेति च अहो नित्र कथं यादि वृत्तत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवाभुन् मा दृशेत् कित्यतामिति उत्तमसफलस्य अयं भविष्यति न संशयः यद्दत्तं तु सत्कर्म सुरक्षित्वं च समाचरं तत्ते कर्माभिदास्यामि दास्यन्ति
साधव साधुभूषणः सत्कर्मणि कृते तस्मिन् सनेत्रवृत्ततायोः गमिष्यति क्षणात् भक्तिः सर्वदा प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरविद्विश्रुतं नारदो विस्मयं लेवे नेदं ज्ञातमिति ब्रुवन् नारदवाच अनया आकाशवान् यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सोदवाच तत्र त्वापि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चित् निश्चित्य नोच्यते असात्यं केचन प्रोचुः दुर्ज्ञेयमिति चापरे मूकीभूतास्तथान्येतु ह्रियन्दस्तु पलायिताः आहागारो महानासित्रे त्रैलोक्य विस्मयावहः वेदवेदान्तकोशश्च गीतापाडिर्विबोधितं भक्तिज्ञानविराहाणं नोददिष्टत्रिकं यदा उभायो नापुरस्तीति कर्णे कर्णे अजपञ्चनाः योगिना नारदे नाभे स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुं यत्रैरिह्यमानुषैः एवं ऋषिगणैः पृष्टैः निर्णयोक्तुं दुरासदं ततश्चिन्तादरसोत बदरीवनमाहतः तपश्चरामि छात्रेति तदत्तं कृतनिश्चयः तावत् तदर्शवरदः सनकादिर्मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारद उवाच इदानीं भूरिवाक्येन भवद्भिः सङ्गमो अपवर्त् कुमार भ्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो यो हिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन संयुक्तः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कदा मात्रैकजीविनः हरिशरणं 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 नित्यं एवं हि मुखे वचः हरिशरणं एवं हि नित्यं येषां मुखे वचः हरिशरणं एवं हि नित्यं येषां मुखे वचः अधकालसमादिष्टा जरायुष्मन्नबाधते येषां भ्रूभङ्गमात्रेण द्वारपालो हरे पुरा ओम निबदितो सत्यो यत्कृपादपुरं गदो अहो वाक्यस्य योगेन दर्शनं वदामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरिः अशरीरकिरोक्तं यत्तत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविराहाणं सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारावोचुः मा चिन्तां कुरुते वर्षे हर्षं चित्ते समावह उपाय सुखसत्यत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीर्योगभास्करः तयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्तिसंस्थापना सदा ऋषिभिर्बहवो लोके पन्थाः प्रकटीकृताः श्रमसात्यास्ते ते सर्वे प्रायस्वर्गफलप्रदाः वैकुण्ठसाधकपन्थ सद्गोप्य हि वर्तते तस्योपदेष्टपुरुषः प्रायो वाक्येन लप्यते तद्वर्मदपनिर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तः प्रसन्नदीः द्रव्ययज्ञास्तवो यज्ञ योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञास्ते देदुकर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्पृतोपतिः श्रीमद्भागवतालाभः सद्गीतसुखादिभिः श्रीमद्भागवतलाभः सद्गीतसुखादिभिः भक्तिज्ञानविराहाणं तद्घोषेण बलं महत् रजिष्यति त्वयो कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतत्वनेः कलेर्दोषा इमे सर्वे सिंहशब्दात् मृगा इव ज्ञानवैराग्यसंयुक्त भक्तिप्रेमरसावः प्रतिगेहं प्रतिजनं ततक्रीडं करिष्यति नारद उवाच वेदवेदान्तकोशश्च गीतापाडिः प्रबोधितं भक्तिज्ञानविराहाणं नोददिष्टत्रिकं यदा श्रीमद्भागवतालाभात् तत्कथं बोधमेष्यति तत्कथासुत्तु वेदार्थः श्लोके श्लोके पदे पदे चिन्तन्तु संशयं हीनं भवन्तु अमोघदर्शनः विलम्बो नात्र सदत्तव्यः शरणागतवत्सलाः कुमारावचुः वेदोपनिषदां सारात् जाता भागवती कथा अत्युत्तमा तदोपाधि तदद्भुता फलाकृतिः आमूलाक्रं रसस्तिष्ठन् नास्ते न स्वात्यते यदा स भूयः सम्प्रदग्बोधः फले विश्वमनोहरः यदा दुक्ते स्थितं सर्भिः न स्वादो योपकल्पते पृथग्बोधं हि तद्गव्यं देवानां रसवर्तनं यक्षुणामपि मत्यान्तं शर्करा व्याप्य तिष्ठति पृथग्बोधा च सामिष्टा तदा भागवती कदा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविराहाणं स्थापनाय प्रकाशितं वेदान्तवेदसुस्नादे गीताया अभिकर्तरि फलिताभवति व्यासे मुह्यति अज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सत्यो निर्बाधो बादरायणः तत्र ते विस्मयक्तिकेन
यद प्रश्न करो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम् अर्धवाच यद्दर्शनं च विनिहन्त्य अशुभानि सत्यः श्रेयस्तनोति भवदुःखदवार्तिदानां निःशेषशेषमुखगीतकदैकपाणाः प्रेमप्रकाशहृदये शरणं कदोऽस्मि भाग्योदयेन बहुजन्मसमर्चितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमतान्तकार नाशं विदाय हि तदो उदयदे विवेकः। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम तृतीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयोऽध्यायः। नारदोवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र काव्यमजायज्ञः स्थलं तत्त्वाच्यतामिह महिमा सुखशास्त्रस्य वक्तव्यवेदपारगैः यद्विदिवसैः श्राव्या श्रीमद्भागवती कथा को विधिस्तत्र कर्तव्यो ममेदं ब्रुवतामिदः। कुमारौचौ शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गात्पारसमीपे तु तडमानन्तनामकं नानाऋषिगणैर्जुष्टं देवसिद्धनिषेवितं नानातरुदताकीर्णं नवकोमलबालकं रम्यवेकान्तदेशस्थं हेमपद्मं सुसौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यः प्रयत्नतः अपूर्वरसरूपाच्च कदा तत्र भविष्यति पुरस्तं निर्बलं चैव जराजीर्ण कलेवरं तत्त्वयं च पुरस्कृत्य भक्तिस्तत्र गमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कदा शब्दं समाकन्य तत्रिघं तरुणायते तत्रिघं तरुणायते तत्रिघं तरुणायते। सुदुवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गङ्गादडं समाचक्मुः कदा बाणाज्ञ सत्वरः यदा यादास्थलं ते तु तदा कोलाहलोऽप्यभूत् भूलोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूष पाणाय रसलम्बडाः धावन्तोऽप्यायुः सर्वे प्रथमं ये च वैष्णवः भृगुर्वसिष्ठस्यवनश्च गौतमो मेधादिदेवरादो रामस्तथा कादिसुतश्च साकुलो मृगण्डपुत्रात्रिज पिप्पलादाः योगेश्वरो व्यासपराशरो च छायाशुको जाजलिलक्ष्मीमुख्याः सर्वेऽप्यमे मुनिगणः सखपुत्रशिष्याः स्वस्त्रिभिरायुर्अधिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रस्तन्त्रासमूर्तयः दशशब्दपुराणानि षट्शास्त्राणि तदायुयुः गङ्गात्यस्तत्र पुष्करादिसरांश च क्षेत्राणि च दश सर्वदण्डकादिवनानि च नहादयो ययुस्तत्र देवगन्धर्वदानवः उडत्वा तत्र नायादान् भृगुसम्बोध्य चाणयत् दीक्षत नारदेनाद तत्तमासनम् उत्तमं कुमारा वन्दिता सर्वैः निषेधो कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणाः तदन्यत्र निवोकसः वेदोपनिषदो अन्यत्र तीर्थान्यत्र स्त्रियो अन्यतः जयशब्द नमशब्दः शङ्खशब्दस्तदैव च चूर्णराजप्रसूनानां निक्षेप सुमहानभूत् विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन्। सुदुवाच एवं दयेषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यम् उच्यते स्पष्टं नारदाय महात्मने। कुमारवचः आदिदे वर्ण्यते अस्माभिः महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कदा यस्याः श्रवणमात्रेण हरिचित्तं समाश्रयेत् वृन्दाष्टादशसाहस्रो द्वादशस्कन्धसंहितः परिषत्सुखसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमदे अज्ञानतपुमान् यावत् कर्णकथा नास्ति सुखशास्त्रकथाक्षणं किं सुधैर्बहुभिः शास्त्रैः पुराणस्य भ्रमावहैः एकं भागवतं शास्त्रं मुक्तिदानेन गच्छति कदा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पावनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न थयाकाशी पुष्करं न प्रयागं सुखशास्त्रकथायाश्च फलेन समुदां नयेत् श्लोकात्मं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदिच्छसि परां गतिं वेदादिर्वेदमादाच्च पौरुषं सूक्तमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागश्च कालसंवत्सरात्मकः
ब्राह्मणश्च अग्निहोत्रं च सुरभित्वादशी तदा तुलसिश्च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्पदप्राज्ञैः न पृथग्भावयिष्यते यश्च बाहवदं शास्त्रं वाचयेत् अर्थतो अनिशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्थं श्लोकपादं वा पठेत् बाहवदं च यः नित्यं पुण्यम् अवाप्नोति राजसूय अश्वमेधयोः उक्तं बाहवदं नित्यं कृतं च हरिचिन्तनं तुलसीभूषणं चैव देवॄणां सेवनं समम् अन्तकाले तु येनैव श्रूयते शुकशास्त्रवाक् नृत्य तस्यैव वैकुण्ठं गोविन्द अपि प्रयच्छति हेमसिंहयुधं चैदत् वैष्णवाय तदादिच्च कृष्णेन सकसायुज्यं च स पुमां लभते ध्रुवम् आजन्ममात्रमपि येन षडेन किञ्चित् चित्तं विधाय शुकशास्त्रकथानपीता चाण्डालवश्च खरवत् वदतेन नीतं मिथ्या स्वजन्म जननी जनिदुःखवाचा जीवश्चवो निगदितः सदुपापकर्म येन श्रुतं सुखकथा वचनं न किञ्चित् दिक्तं नरं वसुसमं भुविवारुरूपम् एवं वदन्ति दिविदेव समाजमुख्याः दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्यनैव लप्यते देनयोगनिते धीमन् स्वदव्यास प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मदं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मदम् अशक्यत्वात् खलु प्रोत्यो विशेषो गात्र शुकाक्ष्यया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुम् असक्यत्वात् शब्दः श्रवणं मदम् सत्तादश्रवणे नित्यम् आहे तावत्ति यद्बलं तद्बलं सुखदेवेन शब्दः श्रवणे कद्कृतं मनसश्च अजयाद्रोहात् पुंसं चैवायुष्यक्षयात् कले दोषबहुत्वाश्च शब्दः श्रवणं मदं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं शब्दः श्रवणे लभेत् यज्ञात् गच्छति शब्दाहो गच्छति व्रतात् तपसो गच्छति प्रोच्यैः तीर्था नित्यं हि गच्छति योगात् गच्छति शब्दाहो ध्यानज्ञानश्च गच्छति किं प्रोमो गर्जनं तस्य रे गच्छति शृणुवाच स आश्चर्यम् एतत् कथितं कथानकं ज्ञानादिधर्मान् विघ्नय्य सम्प्रदं निश्चयसे बाहवतं पुराणं जातं कुतो योगविदादिसूचकं सूतवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं कन्तुमुद्यतः एकादशं परिश्रुत्याप्युत्तमो वाक्यमब्रवीत् उद्वाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्यते महती चिन्तां तां श्रुत्वा सुखमावह आहुतो अयं खलिर्घोरो भविष्यन्ति पुनः खला तत्सङ्गेनैव सन्तो अपि गमिष्यन्ति उक्लतां यदा तदा भारवती भूमिः गोरूपेयं खमाश्रयेत् अन्यो न दृश्यते त्रादा तत्र कमललोचन अधसत्सु दयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सकुणो जातो निराघोर अभिचिन्मयः तत्त्वयोगेन देवभक्तः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टम् अधिकिञ्चित् विचार्य इत्युक्तवच श्रुत्वा प्रवासे अचिन्तयत् हरिः भक्तावलम्बनार्थाय किं विधेयमयेति च स्वकीयं यद्भवेत्तेजश्च बाहुवते अददात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेन इयं वाङ्मयीमूर्तिः प्रत्यक्षा वर्तते हरिः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी शब्दः श्रवणं तेन सर्वेभ्यप्यधिकं कृतं साधनानि तिरस्कृत्य खलु धर्मो अयं ईरितः दुःखदारिद्र्य दौर्भाग्य पापप्रक्षालनाय च कामक्रोधजयार्थं हि खलु धर्मो अयं ईरितः अन्यदा वैष्णवी माया देवैरभिसुदुश्च च कथं त्याज्यात् भवेत् बुम्भिः शब्दः अदप्रकीर्तितः सुदोवाच एवं नखाः श्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यम् एकम समुत्तदानीं तदुच्यते संशृणुशौनकत्वं भक्तिं सदौदौ तरुणौ गृहीत्वा प्रेमैकरूपा सकसाभिरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां च कथां बाहुवतार्थभूषां सुचारुवेषं सदृशुः सतस्याः कथं प्रविष्टा कथमाहदेयं मध्ये मुनिनां इति तर्कयन्तः ऊचो कुमार वचनं तदानीं कथार्थतो निष्पदितातुनेयम् एवं गिरसा ससुधा निशम्य सनत्कुमारं निजगादनम्रा भक्तिर्वाच भवद्भिरत्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं दृष्टां यधुना ब्रुवन्तु ब्राह्मा इदं तां गिरमुचिरेते भक्तेषु गोविन्द स्वरूपगत्री प्रेमैकदत्री भवरोगहन्त्री सात्वं च दृष्टस्व सुधैर्य संशया निरन्तरं वैष्णवमानसानि तदोऽपि देवशाः कलिजः इमे त्वां द्रष्टुं न शक्तः प्रभुवाभितोखे एवं तदाज्ञावसरे अभिभक्तिः तदा निषण्ण हरितासचित्ते सकलभुवनमध्ये निर्धनास्ते अभिधन्य
निवसति हृदि येषां श्रीहरिर्भक्तिर्येह हरिरपि निजलोकं सर्वदा दो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनतः भ्रूमात्यते किम् अधिकं महिमानम् एवं ब्रह्मात्मकस्य विवाहपदापि तस्य यत् संशयान् निखदिते लभते सुभक्ता स्वदावे कृष्णसमदाम् अलमन्यधर्महि। श्री हरे नमः श्री नमः गोपिकार्जुनस्मरण गोविंद गोविंद। अथ चतुर्थोऽध्यायः। सदुवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं यजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमालिकर्णश्यामः पीतवासः मनोहरः काञ्चीकलापरुचिरो रसन् मुकुटकुण्डलः त्रिपङ्कललितश्चारु कौस्तुभेन वराजितः कोडिमन्मथलावण्यः हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान् अमलानि च वैकुण्ठवासिनो ये च वैष्णवा उत्तमादयः तत्कथा श्रवणार्थं ते गूढ़रूपेण संस्थिताः। तदा जयजया रावो रसवृष्टिरलौकिकी चूर्णप्रसून्नवृष्टिश्च मुहुशङ्करव अप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिक अयं महिमा मुनीश्वराः शब्दाः जन्यो अत्यविलोकितो मया मूढाषडाये पशुपक्षिणात्र सर्वे अपि निष्पापतमा भवन्ति अहोन्तुलोके ननु अस्ति किञ्चित् चित्तस्य स्वदाय खलु पवित्रम् अहोगवित्वं च करं तदैव कदा समानं भुवि नास्ति चान्यत् के विशुत्यन्ति वदन्तु मह्यं शब्दः यज्ञेन कदा मयेन कृपालुविर्लोकहितं विचार्य प्रकाशित कोऽपि नवीनमार्गः। कुमारावचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः शब्दाः यज्ञेन खलु पुनन्ति ते सत्येन हीना पितृमातृदूषकाः कृष्णाकुलाश्च आश्रमधर्मवर्जिताः एताम्बिका मत्सरिणोभिहिंसकाः शब्दाः यज्ञेन खलु पुनन्ति ते पंचोक्रपापा छलच्छत्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः शब्दाः यज्ञेन खलु पुनन्ति ते कायेन वाचा मनसाभिपादकं नित्यं प्रकुर्वन्ति षडाहटेन ये परस्वपुष्टा मलिना दुराशयः शब्दाः यज्ञेन खलु पुनन्ति ते। अर्थते कति कीर्तयिष्यामः हिरिगासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रचायते तुंगपत्रतले पूर्वम् अबुद्पत्तनम् उत्तमं यत्र वर्णः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेव पुरे तस्मिन् सर्ववेदविशारदः सौदस्मात्तेषु निष्णादो द्वितीयव भास्करः भिक्षुः वित्तवां लोके तत्प्रख्यातुन्दुली स्फुरदा स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तरथा क्रूरा प्रायशो बहुजल्पिका शूरा च गृहगत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा तम्बत्यो रममाणयोः अर्थकामस्तयोरासन्न सुखाय गृहादिकं पश्चाद्धर्म समारब्धाः ताप्त्यां सन्तानि हेतवे गोपहिरण्यवासांसि येनेप्यच्छद सदा धनार्थं धर्ममार्गेण दाप्यं तीदं तदापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो पुरुषम् एकदा सद्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने दृशितो जातस्तडाहं समुपेयवान् पीत्वा जलं निषन्नस्तो प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्यासी कश्चित् आगतः दृष्ट्वा पीतजलं तं तु विप्रो यादस्तदन्तिकं नत्वाच्च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यदिर्वाच कथं रोदिषि विप्रत्वं खादे चिन्ता बलियसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मणोवाच किं ब्रवीमि ऋषे दुःखं पूर्वभावेन सञ्चितं मदीय पूर्वजास्तोऽयं कवष्टम् उपपुञ्चते मद्दत्तनैव गृह्णन्ति प्रीत्या देवा त्वचादयः प्रजादुःखेन शून्योऽहं प्राणं त्यक्तुम् इहागतः दिग्जेविदं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चाणपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया तेन सा वन्त्या सर्वदा भवेत् यो मया रोपितपक्षः स्वभिः वन्त्यत्वम् आश्रयेत् यत्परं मद्गृहायादं तस्य शीघ्रं विनश्यति निर्वाक्यस्य अणपत्यस्य किमदो जीवितेन मे यो त्यक्त्वा स रुरोदोच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यथेश्चित्ते करुणाबुद्गरीयसि तद्बालाक्षरमालं च वाचयामास योगवान् सर्वज्ञात्वा यदि पश्चात् विप्रमोचे सविस्तरं यदिर्वाच मुंशज्ञानं प्रचारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासात्य त्यज संसारवासनां
शृणु विप्रमयादे अत्य प्रारत्वं तु विलोहितं शब्दजन्मावधि तद पुत्र नैव च सन्तते सखरो दुःखम् अवापाङ्गपुरा तदा रे मुञ्जात्य कुटुम्बाशां संन्यासे सर्वदा सुखं ब्राह्मणवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजां यहं प्राणं त्वदग्रे शोकमुर्चितः पुत्रादिसुखहीनो हयं संन्यास शुष्क एव हि गृहस्थसरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राप्रवित्सदबोधन चित्रकेतुर्गदकष्टं विधिलेख विमार्जनात् न यास्यसि सुखं पुत्रात् यदा दैव हदोत्यमः अधो हडेन युक्त असि हर्तिनं हिं वदाम्यहं तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं वक्षये पत्न्यात्वं तदपुत्रो भविष्यति सत्यं शौचं दया दानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं धेनपुत्रादिनिर्मलः एवमुक्त्वा योगी विप्रस्तु गृहमागतः पत्न्या पाणुफलं दत्त्वा स्वयं यादस्तु कुत्रचित् अरुणि कुटिला तस्य सख्यक्रे च रुरोधः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलपक्षेण गर्भः स्यात् गर्भेण उदरवर्तिता स्वल्पपक्षं तदा शक्तिः पथकार्यं कथं भवेत् दैवात् घाडी दैवेत् ग्रामे पलायेत् गर्भिणी कथं सुखमं निवसेत् गर्भस्थं पक्षे कथम् उत्सृजेत् दीर्घच्छेदा खदो गर्भस्तदा मे मरणं भवेत् प्रसुतौ तारणं दुःखं सुकुमारी कथं सखे मन्तायमयि सर्वस्वं ननान्ता संहरेत् तदा सत्यशौचादिनियमो दुरारत्यस्य दृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते अन्त्यावा विधवा नारी सुखिनी चेदि मे मदिः एवं कुदर्कयोगेन तत्फलं नैव पक्षितम् अत्यावृष्टं फलं भुक्तं चेदि दहेरिदम् एकदा भगिनी तस्याः तद्गृहं स्वेच्छया कदा तदग्रे कथितं सर्वं चिन्तयेयं महदिः मे दुर्बलादेन दुःखेन क्षणुजे करवाणि किं सा प्रवीण मम गर्भो अस्ति तं दास्यामि प्रसूदितः तावत् कालं सगर्भे वः गुप्तादिष्टगृहे सुखं वेत्तत्वं न मत्पदेर्यश्च सदे दास्यति बालकं षाण्मासिको मृदो बाल इति लोको विवदिष्यति तं बालं पोषयिष्यामि नित्यमाहत्य ते गृहे फलमर्पयतेन्वैत्वं परीक्षार्थं तु साम्प्रतं तदाचरितं सर्वं तदैव स्त्री स्वपापतः अधकालेन सा नारी प्रसूता बालकं तथा आनीय जनको बालं रहस्य तुन्दुलीं तदौ दयाच्च खदितं वत्रे प्रसूत सुखमर्पगः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् अधो दानं तुजादिभ्यः जातकर्म विधाय च गीतवादित्रघोषो अभूत् तद्वारे मङ्गलं बहु भर्तृक्रे अप्रवित् वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुक्ता कथं पुष्णामि बालकं मत्ससुश्च प्रसूताय मृदो बालस्तु सवर्तते ताम् आहार्य गृहे रक्ष साधे अर्भं पोषयिष्यति पदिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य तुन्दुकारिति नाममात्र प्रतिष्ठितं 3 मासे निर्गते चाद साधेन शुशुभे अर्भगं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्न विप्रस्तु संस्कारान् स्वयमाददे मत्वाश्चर्यं जना सर्वे तुतृक्षार्थं समागतः वाक्योदयो अधुना जात आत्मदेवस्य पश्यत जन्म बालप्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तत्र कस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जादौ तरुणौ तनया बुभौ गोकर्णपण्डितो ज्ञानि तुन्दुकारी महाकलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्तितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरसर्वजनद्वेषि परवेश्मप्रदीपकः तारणायर्पकान् कृत्वा सत्यगोपे न्यपादयत् हिंसकशस्त्रधारी च दीनान्तानां प्रपीडकः चाण्डालविरदो नित्यं पाशहस्तस्पसङ्गतः देन वैश्याकुसङ्गेन पितृं वित्तं तु नाशितम् एकदा पितरौ ताट्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चहि धनहीनो रुरोधः वन्द्यत्वं तु समीचीनं सुकुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्रणस्त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णे गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन्
असार खलु संसारो दुःखरूपी विमोहकः सुतकस्य कनदलं कस्य स्नेहवन् ज्वलदानिशं नचेन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनिर्येकान्तजीविनः मुञ्चज्ञानं प्रजारूपं मोहदो नरके गतिः निबदिष्यति देहो यम सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य कन्तुकाम पिता प्रवृत्त किं कर्तव्यं वने ताद तत्त्वं वद सविस्तरम् अन्तकोपे स्नेहपाशे बद्धपङ्कुरहं षडः कर्मणा पतितो नूनं मामोत्तरदयानिधे गोकर्णोवाच देह अस्ति मांसरुद्रे अभिमदित्यजत्वं ध्याया सुधादिषु सदा ममदां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्कनिष्ठं वैराग्यराघरसिको बभुभक्तिनिष्ठः धर्मं भजस्व सददं त्यजलोकधर्मान् सेवस्व साधुपुरुषान् जहि कामदृष्टाम् अन्यस्य दोषगुणचिन्तनम् आशु मुक्त्वा सेवा कदारसमहो नितरां पिबत्वम् एवं सुदोक्तिवसतो अविगृहं विहाय यादो वनं स्थिरमधिर्गतषष्टिवर्षः युक्तो हरिरनुदिनं परिसज्य यासु श्रीकृष्णमापनियतं दशमस्य पाडात् श्रीहरे नमः शरि नमः गोपिका जीवनस्मरण अथ पंचमोऽध्यायः सुदवाच पितर्युपरदेतेन चरणी ताडिता प्रशं क्व वित्तं तिष्ठति ब्रूहि हनिष्यलत्तया न चेत् यदि तत्वाक्यसन्त्रासान् जनन्या पुत्रदुःखदः क्रोभे बाधो कृतो दातुर्देन सा नितनं कदा क्व कर्णस्य यात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि पान्तवः दुन्दुखारी गृहे अधिष्ठत् पञ्चपन्य वधुव्रतः अच्युक्रकर्मकर्ता च तत्पोषणविमूढतिः एकदा कुरडास्तास्तु भूषणानि अभिलिप्सवः तदत्तं निर्गतो गेहात् कामन्तो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं व्यस्म पुनर्गतः दाभ्या यच्छत् सुवस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यशुभनयं नित्यम् अदो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मार्गयिष्यति निश्चितम् अदो अर्थगुप्तये गुरुगूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामः यत्र कुत्रचित् इदिदा निश्चयं कृत्वा सुप्तं सम्पत्य रश्मिभिः पाशं गन्धे निदा यास्या तन्मृत्युम् उपचक्रमुः त्वरितं न ममारासुव चिन्तायुक्तस्तदा तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षुभुः अग्निज्वालादिदुःखेन व्याहुलो निधनं कतः तं देहमुमुचुर्गत्ते प्रायः साहसिका स्त्रियः न ज्ञातं तत्र कस्यन्तु केनापीतं तदैव च लोकहे पृष्ठा वदन्ति स्म दूरं ज्ञातप्रियो हि नः आगमिष्यति वर्षास्मिन् यत्त्वलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टाणां कारयद्बुधः विश्वासे स्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासं कामिनं रसवर्तनं हृदयं सुरदारापं प्रियकोणां योषितां संहृत्य वित्तं ता यादः कुरुडा बहुपत्रिकाः तुन्दुकारी बभूवाद महान् प्रेत कुकर्मदः आत्युरूपधरो नित्यं दावन्तसदिशो अन्तरं सीतादव परिक्लिष्टो निराहार पिपासितः न लेपे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो हृदं लोकात् अबुध्यत अनादं तं विदित्वैव कयाश्रात्तम् अचीकरत् यस्मिन् स्थिते तु संज्ञादि तत्र श्राद्धम् अवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयवान् रात्रौ गृहाङ्गणे स्वप्तुम् आहतो अलक्षितपरहि तत्र सुप्तं न स विज्ञायः तुन्दुखारी स्वबन्तबान्धवं निषेधे दर्शयामास महारोत्रधरं बभुः सकृन्मेष सकृत् अस्ति सकृश्च महिषो अभवत् सकृदिन्द्रः सकृच्चाग्निः पुनश्च पुरुषो अभवत् वैपरीत्यम् इदं दृष्ट्वा गोकर्णो दैत्यसंयुतः अयं दुर्गतिः कोऽभिः निश्चित्याद तमब्रवीत् गोकर्णोवाच हस्तम् उक्रधरो रात्रौ कुतो यादो दशामिमां किं वा प्रेतपिशाचो वा राक्षसो असिति संसनः सुदवाच एवं पृष्ठस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संख्यामात्रं चकारः तदा अञ्चलव जलं कृत्वा गोकर्णस्थम् उदैरयत् तच्चैकः हतपापो असुः प्रभक्तमुपचक्रमे प्रेतोवाच अहं भ्राता त्वदीयो अस्मि तुन्दुकारिति नामदः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणा नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीवदुःखेन मारितः
पादप्रेतत्वमापन्नः दुर्दशं च वहाम्यहं पादाहारणे जीवामि दैवाधीन फलोदयात् अहो पन्तो कृपा सिन्धो भ्रातर्मामाशु मोचयं गोकर्ण वचनं श्रुत्वा तस्मै वाक्यमदा प्रवृत्ति गोकर्णोवाच तदत्तं तु कया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तासि ममाश्चर्यमिदं महत् कया शास्त्रं न मुक्तिश्चेत् उपायो न अपरस्तिः किं विधेय मया प्रेद तत्त्वं वद सविस्तरं प्रेदवाच गया शास्त्र सदेनापि मुक्तिर्मे न भविष्यति उपायम् अपरं कञ्चित्त्वं विचार्य साम्प्रतम् एतद्वाक्यमाहर्य गोकर्ण विस्मयं गतः शतशास्त्रेण मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आदिष्टप्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च तुन्दुकारि निजस्थानं ध्यानादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं तदत्यगात् प्रातस्तमाकथं दृष्ट्वा लोकप्रीत्या समागतः तत्सर्वं कथितं तेन यच्चातं च मया यदा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते अपश्यन् पश्यन्तः शास्त्रसञ्चयान् ततः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै ददा द्वभ्यं नमो जगत्साक्षिणे ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा सूर्यः स्फुटमित्यप्यभाषत श्रीमद्भागवतान् मुक्तिः शब्दाहं वाचनं गुरु इति सूर्यवच सर्वैः धर्मरूपं तु विश्रुतम् सर्वप्रयत्नेन कर्तव्यं सुकरमत्वितं गोकर्णनिश्चितं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामजना पङ्क्वन्तवृत्तमन्ताश्च देवैः पापक्षयाय वै पङ्क्वान्तवृत्तमन्ताश्च देवैः पापक्षयाय वै समाजस्तु सहाञ्जातो देवविस्मयकारकः यदि वासनम् आस्ताय गोकर्णो अहतियत्कथां स प्रेताभिः तदा आयातः स्थानं पश्यन् इतस्ततः शब्दग्रन्थियुतं तत्र पश्यत् केचकम् उच्छ्रितं तन्मूलचित्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातुरूपे स्थितिं कर्तुम् असक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं शोधारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजा अकरोत् दिनान्ते रक्षितागाथ तदा चित्रं बभूवः वंशिकग्रन्थिभेदो अभूत् स शब्दं पश्यतां सदां तृतीये अग्नि तदा सायं तृतीयग्रन्थिभेदनम् एवं शब्ददिनश्चैव शब्दग्रन्थिविभेदनं कृत्वा च द्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरो जातः तुलसीताममण्डितः पीतवासः कणस्यामो मुकुडि कुण्डलान्वितः अनामभ्रातरं सत्यो गोकर्णमिति च प्रवृत्ते त्वयाहं मोचितो पन्तु कृपया प्रेतकश्मलात् धन्या बाहवती वार्तप्रेतपीडा विनाशिनी शब्दः अभि तदा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि शब्दः श्रवणे स्थिते अस्माकं प्रणयं सत्यः कदा चेयं करिष्यति आत्मं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं श्रवणं विदहेत् पापं पापकः समितो यदा अस्मिन् वै भारते वर्षे सूर्यभिर्देव संसदि अघदाश्राविणां पुंसां निष्फलं जन्म कीर्तितं किं मोहदो रक्षितेन सुपुष्टेन बलीयसा अत्रुवेण शरीरेण सुखशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मवर्णत्वं दुर्गन्धं पात्रं मूत्रप्रदेशयोः जराशोकविभागार्थं रोगमन्तिरमातुरं दुष्पुरं दुत्तरं दुष्टं सदोषं क्षणपङ्कुरं कृमिविट्टभस्मसंज्ञातं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतो यम साधयन्नहि यत्प्रातसंस्कृतं चान्नं सायं तश्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता शब्दः श्रवणालोके प्राप्यते निकटे हरिः अधो दोषनिवृत्त्यर्थं एतदेव हि साधनं बुद्बुदा इव द्वयेषु मशका इव जन्तुषु जायन्ते मरणा इव कदा श्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तं ग्रन्थिभेद कदाश्रवात् जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदः कदाश्रवात् विद्यते हृदय ग्रंथि चित्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि शब्दः श्रवणे कृते संसारकर्तमालेव प्रक्षालन पठियसि कदा तित्ते स्थिते चित्ते मुक्तिरेव बुधि स्मृतः एवं प्रभृति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरत्युक्तिमण्डलम्
सर्वेषां पश्यतां बेजे विमानं तुन्तुलीसुतः विमानवैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्णोवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां जुगपत्कृतः श्रवणं समवाक्येन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तः हरिप्रियाः हरिदासावोचुः श्रवणस्य विभेदेन फलभेदो अत्र संस्थितः श्रवणं तु कृतं सर्वैः न तथा मननं कृतं फलभेदस्ततो जातो भजनात्तपि मानद सप्तरात्रम् उपोष्यैव प्रेतेन श्रवणं कृतम् अननादि तथा तेन स्थिरचित्ते कृतं श्रुतं अतृडं च हदं ज्ञानं प्रमादेन हदं श्रुतं सन्दिग्धो हि हदो मन्त्रो व्यक्रचित्तो हदो जपः अवैष्णवो हदो देशो हदं शास्त्रम् अपात्रकं हदम् अश्रोत्रिये दानम् अनाचारं हदं कुलं यस्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चलामदिः एवमादि कृतं चेत् स्यात् तथा वै श्रवणे फलं पुनः श्रवन्ते सर्वेषां वैकुण्ठे वसति ध्रुवं गोकर्णतव गोविन्द गोलोकं दास्यति स्वयम् एवमुक्त्वा ययो सर्वे वैकुण्ठं हरिकीर्तनः श्रावणे मासि गोकर्णः कदा मूचे तदा पुनः सप्तरात्रवधिं भूयः श्रवणं तै कृतं पुनः कदा समाप्तो यज्जातं श्रूयतां तश्च नारद विमानैः सकतभक्तैश्च हरिराविर्बभूवः जयशब्दा नमःशब्दाः तत्रासन् बहवस्तदा पाञ्चजन्यद्वयं चक्रे हर्ष तत्र स्वयं हरिः गोकर्णं तो समालिङ्ग्य आहरोत् स्वसदृशं हरिः श्रोत्रनान्यान् द्वानश्यामन् पीतकौशेयवाससः किरीटिनः कुण्डलिनः तदा चक्रे हरिक्षणात् तत्रामि ये स्थिता जीवः आस्वचाण्डालजातयः विमाने स्थापितास्ते अभिः गोकर्णकृपया तदा प्रेषितः हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स्वगोपालो गोलोकं गोपवल्लभं कदा श्रवणतः प्रीतः निर्जयो भक्तवत्सलः अयोध्यावासिनः पूर्वं यदा रामेण सङ्गताः तदा कृष्णेन ते नीता ओ गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सित्तानं न कदा तं लोकं हि कदास्ते तु श्रीमद्भागवतश्रवात् भ्रूमात्रदे किं बलवृन्दमुज्ज्वलं शब्दाः यज्ञेन कथासु संजितं कर्णेन गोकर्ण कथाक्षरो यैः पीतस्ते गर्भकथा न भूयः पादाम्बपर्णाशनदेहशोषणैः तपोभिर्वक्रैः शिरकालसञ्चितैः योगस्य संयान्ते नदं तदां गतिं वै शब्दः कदा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्य मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्रदः आख्यानं एतत् परमं पवित्रं श्रुतं सकृत्वै वेदहेत् अभौगम शास्त्रे प्रयुक्तं पृथुतृप्तिमावहेन् सुबाडात् अवनर्भवं च शास्त्रे प्रयुक्तं पृथुतृप्तिम् आवहेत् नित्यं सुबाडात् अवनर्भवं च शास्त्रे प्रयुक्तं पृथुतृप्तिमावहेन् नित्यं सुबाडात् अवनर्भवं च शास्त्रे प्रयुक्तं पृथुतृप्तिमावहेन् नित्यं सुबाडात् अवनर्भवं च शास्त्रे प्रयुक्तं पृथुतृप्तिमावहेन् नित्यं सुबाडात् पुनर्भवं शास्त्रे प्रयुक्तं पृथुतृप्तिमावहेन् नित्यं सुबाडात् अवनर्भवं च श्री हरि नमः शरि नमः गोपिका जमनस्मरण गोविंद गोविंद अथ षष्ठोऽध्यायः कुमारावचो आदिते सम्प्रवक्ष्यामः शब्दः श्रवणे विधिं सहायवसुभिश्चैव प्राय सात्योऽपि स्मृतः दैवक्त्यन्तं समाहूय मुहूर्तं पृच्छ्य यत्नतः विवाहे यादृशं व्यक्तं तादृशं परिकल्पयेत् नवस्य आस्मिनोर्जौ च माहर्षिष शुचिर्नवाः एते मासा कथारम्भिर्श्रोतॄणां मोक्षसूचकाः मासानां विप्रहेयानि हि दानि त्याज्यानि सर्वदा सहायश्चेतरे तत्र कर्तव्यः सोत्यमाश्च ये इदेशे देशे तदा सेयं वार्ता प्रेष्य प्रयत्नतः भविष्यति कदा छात्र आहन्तव्यं कुटुम्बिभिः दूरे हरिकदा केचित् दूरे चाच्युतकीर्तनाः स्त्रियसूत्रादयो ये च तेषां बोधो यदो भवेत् देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुकाः देशेव पत्रं प्रेष्यं च तत्लेखनमिदीरितं सदां समाजोपविदा सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कदा छात्र भविष्यति श्रीभागवत पीयूषपाणाय रसलम्बडाः भवन्तश्च तथा शीघ्रम् आयात प्रेमतत्पराः नावकाश कदाचित् चेत् दिनं मात्रं तथा वित्तु सर्वदा आगमनं कार्यं क्षणोऽत्रैव सुदुर्लभः एवम् आहारणं देशं कर्तव्यं विनयेन च
आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तित्ते वापि वने वापि गृहे वा श्रवणं मदम विशाल वसुधा यत्र कर्तव्यं तत् कथास्थलं स्वदनं वाचनं भूमिर्लेपनं तादुमण्डनं गृहोपस्करम् उत्तृत्यः गृहकोणे निवेशयत् अर्वाक् पञ्चाहतः यत्नादास्तीर्णानि प्रमेलयेत् कर्तव्यमण्डपः प्रोच्चैः कदलीकण्ठमण्डितः फलपुष्पदलिर्विष्पक् विधानेन विराजितः चतुर्दिक्षत्वचारोपो बहुसम्पत् विराजितः ऊर्ध्वं सप्तैव लोकाश्चः कल्पनीया सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीया प्रबोध्य च पूर्वं तेषाम् आसनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत् उदङ्मुखः भवेत् वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेत् वक्ता श्रोता च उदङ्मुखस्तदा अथवा पूर्वदिज्ञेयः पूज्यपूजकं मध्यतः श्रोतॄणाम् आगमे प्रोक्तः देशकालादिकोविदिः विरक्तवैष्णवविप्र वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो युधीरो वक्ताकार्यादिनिस्पृहः अनेकधर्मविप्रान्तः स्त्रैणा भाखण्डवादिनः सुखशास्त्रकथोच्चार्य त्याज्यास्ते यदि पंडिताः वक्तुपार्श्वे सहायार्थमन्यः स्थाप्यस्तदापितः पंडित संशयश्चेत्तः लोकबोधनतत्परः वक्ता शौरं प्रकर्तव्यं दिनात् अर्वाक् प्रदाप्तये अरुणोदये असौ निर्वृत्यः शौचं स्नानं समाचरेत् नित्यं संशयपदः कृत्वा सन्त्यात्यं स्वं प्रयत्नतः कदा विघ्नविघाताय गरुणादं प्रबोधयेत् पितॄन् संस्थप्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्य हरिस्तदा कृष्णमूर्त्यस्य मन्त्रेण चरेत् पूजा विधिं क्रमात् तदक्षण नमस्कारान् भोजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गमामोत्तर भवार्णवात् श्रीमद्भागवतस्यापि तदभूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या द्रौपदीव समन्विता अधस्तु श्रीबलं कृत्वा नमस्कारं समाचरेत् स्तुतिप्रसन्नचित्तेन कर्तव्या केवलं तथा श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्णयेभिः स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथमधियोऽयं सफल सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवच प्रोच्य वक्तारं चादभोजयेत् सम्भूष्य वस्त्रभूषाभिः भोजान्ते तं च संस्तवेत् सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानविनाशय तदक्रणीमः पश्चात् कर्तव्य श्रेयसे मुदा शब्दरात्रं यदा शक्त्या धारणीय स एव हि वर्णं पञ्चविप्राणां कदा भङ्गविनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यांस्तथा कीर्तनकारिणः नत्वा सम्भोज्य दत्ताज्ञे स्वयमासनमाविशेत् लोकवित्तधनाघारपुत्रचिन्तां युतस्य च कदाचित्तसुत्तमधिः स लभेत् फलमुत्तमम् आसूर्योदयम् आरभ्य सातत्रिप्रहरान्तकं वाचनीया कदा सम्यक् दीर्घखण्डं सुधीमदा कदा विराम कर्तव्यः मया मध्याह्ने कलिकात्वयं तत्कदा मनु कार्यं वहि कीर्तनं वैष्णवैस्तदा मलमूत्रयात्रं हि लक्वाहारसुखावहः आविश्यानेन कर्तव्यः ह्येकवारं कदातिना उभयस्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा कृतपानं पयपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेत्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कदा श्रवणकारकं नोपवासो वरप्रोक्त कदा विघ्नकरो यदि शब्दः प्रतिनां पुंसं नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकार कदाश्रवे ब्रह्मचर्यम् अधसुप्तिः प्रत्रावल्यां च भोजनं कदा समाप्तो भुक्तिं च कुर्या नित्यं कदा व्रति तीतलं मधुतैलं च करिष्ठान्नं तदैव च भावदुष्टं पर्युषितं जह्या नित्यं कदा व्रति कामं क्रोधं मदं मानं मत्सरं लोभमेव च तम्बं मोहं तदा द्वेषं दोर्यश्च कदा व्रति वेदवैष्णवविप्राणां गुरुगो वृदिनां तदा श्रीराजमहदां निन्तां वर्जयेत्यः कदा व्रति अजस्फलं त्यजं लेच पतितव्रात्यैस्तदा त्यजेत्विट् वेदवाक्यश्च न पतेत्यः कदा व्रति सत्यं शौचं दयां मौनम् आर्जवं विनयं तदा उदारमानसं तत्पदेवं कुर्यात् कदा व्रति दरिद्रस्य क्षयी रोगे निर्वाक्य पापकर्मवान् अणपत्यमोक्षकामः शृणुयाश्च कदामिमाम् अपुष्पकाकवन्त्या च वन्त्याया च मृदार्भगा शबद्गर्भा जया नारिः तया श्राव्य प्रयत्नतः एतेषु विधिना श्राव्य तदक्षयतरं भवेत् अत्युत्तमा कदा दिव्या कोटियज्ञफलप्रदा
एवं कृत्वा व्रतविधिम् उद्यापनमदाचरेत् जन्माष्टमी व्रतम् इव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोत्यापनाग्रहः श्रवणेनैव बोधास्ते निष्कामः वैष्णवा यतः एवं नभः यज्ञे अस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च भक्तश्च भोजाखाद्यादिभक्तितः प्रसाद तुलसीमाला श्रोतृभ्यश्चाद् प्रसाद तुलसीमाला श्रोतृभ्यश्चाद् दीयताम मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जय शब्दं नमः शब्दं शङ्खशब्दं च कारयेत् विप्रेभ्यः याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेत् भवेत् सोदा गीतावाच्या परेहनि गृहस्थश्चेत् तदा होमः कर्तव्य कर्मशान्तये यदि श्लोकं तु जुहुयात् विधिना दशमस्य च पायसमधु सर्वश्च तिलान्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयात्पात् पुराणस्य परमस्य च तत्परः होमाशक्तौ बुधौ होम्यं तत्फलसिद्धये नानाचित्रं निरोधार्थं न्यूनाधिकं दानयोः दोषयो प्रसमाप्तं च बडेन्नाम सकर्षकं देन स्यात् सफलं सर्वं नास्त्यस्मात् अधिकं यतः द्वादशब्राह्मणान् पश्चात् भोजयेन मधुपायसहे तद्या सुपर्णं देनं च व्रतपूर्णत्वहेतवे सक्तो बलत्रयं विधम स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्भुज आवाहन इत्यस्तत् उपचारैः सदक्षिणं वस्त्रभूषणकन्दात्यैः भोजिताय यथात्मने आचार्याय सुधीर्दत्वा मुक्तस्यात् बभुवन्तनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमारवचः इति ते कथितं सर्वं किं वो यशोदमिच्छसि श्रीमद्भागवते नैव भुक्तिमुक्तिप्रखरे स्थिते सोदवाच इत्युक्त्वा ते महात्मानः प्रोचिर्भागवतीं कथां सर्वपापहरां पुण्यं भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वबोधानां शब्दाहं नियतात्मनां यदा विधि तदो देवं तुष्टवः पुरुषोत्तमं तदन्त्यज्ञानवैराग्य भक्तीनां पृष्ठदा परा तारुण्यं परमं चापुत् सर्वभूतमनोहरं नारदस्य कृतात्व अभूत् सिद्धे स्वीये मनोरथे फलके कृत सर्वाङ्गः परमानन्दसमृद्धः एवं कथां समाकन्य नारदो भागवत्प्रियः प्रेमकथया वाचा दानुवाच कृताञ्जलिः नारदोवाच धन्योऽस्मि अनुगृहीतोऽस्मि भवद्भिः करुणापरैः आत्यमे भगवान् लप्तः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यः वरं मन्ये तपोधनः वैकुण्ठस्थो यदा कृष्णः श्रवणात्यस्य लप्यते सुदवाच एवं प्रपदि वै तत्र नारदे वैष्णवोत्तमे हरिब्रह्मण्यसमायादः शुभयोगेश्वरस्तदा तत्राययो षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाप्तिचन्द्रमाः कदावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सतस्यः परमोरुतेजसं सत्यसमुत्थाय तदुर्महासनं प्रीत्या सुरशिस्तम् अभोजयत् सुखं स्थित अवदत् संशृणुता अमलां गिरं श्रीशुकोवाच निगमकल्पतरोर्गलितं फलं सुखमुखाद् अमृतत्रपसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मप्रोजितकैतवत्र परमो निर्मत्सरणं सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिरीश्वरः सत्यो हृत्य अवरुध्यते अत्र कृतिभिः शुश्रूषुभिस्तक्षणात् श्रीमद्भागवतं पुराणतिलकं यत् वैष्णवाणां तलं यस्मिन् परमहंस्यम् एवम् अमलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तत्शृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्य नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अदपिबन्तु सद्वाक्या मामा मुञ्चत कर्हिचित् सुदवाच एवं ब्रुवाणे सदिबादरायनौ मध्य सभायां हरिराविरासित् प्रसादपल्क्युत्तव पाल्गुणादिभिः वृतः सुरशिस्तम् अभूजयश्च तान् दृष्ट्वा प्रसन्नं महदासने हरिं दे चक्रिरे कीर्तनम् अकृतस्तदा भवोपपन्या कमलसनस्तुः तत्र गमत्कीर्तनदर्शनाय प्रसादस्थानधारी तरलकथितया च उत्तमकांस्यधारी वीणाधारी ऋषिः स्वरकुशलतया राघकर्तार्जुन अभूत् इन्द्रावादेन मृदङ्गं जय जय सुकरः कीर्तनिते कुमारा यत्र कृपावक्ता सरसरचनया व्यासपुत्रो बभूव अनन्तमत्य त्रिगमेव तत्र भक्त्यादिकानां नडवत्सुतेजसं
प्रह्लादस्तालधारी तरदगजदय च उत्तम कांस्यधारी वीणाधारी सुरषि स्वरकुशलदया राघगत्तार्जुन अभूत् स्वरकुशलदया राघगत्तार्जुन अभूत् इंद्र अवादीन मृदंगम जय जय सुकराः कीर्तने दे कुमार यत्राग्रे भावभक्त सरसरचनया व्यासपुत्रो बभूव अनन्तमत्य त्रिगमेव तत्र भक्त्यादिकाणं नडवत्सुदेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरे प्रसन्न अभि अच प्रवितत् मत्तवरं भाववृदात् वृणत्वं प्रेदः कदा कीर्तनतो अस्मि साम्प्रतं श्रुत्वेदिहि तत्वाक्यमधिप्रसन्नः प्रेमात्रचित्तः हरिमुच्यते नहाः कादासुच्च सर्वभक्तैः येभिस्त्वया भाव्यमिति प्रयत्नात् मनोदयम परिपूरणीयस्तदेति चक्वान्तर च उक्त्वान्तरदीयदाच्युतः तत्त्वानुमत्तश्चरणेषु नारदस्तस्तथा सुखादीनपि तापसांश्च अधप्रहृष्टः परिनष्टमोहः सर्वयोः प्रीतकथामृतास्ते भक्तिसुधाप्तिं सकरक्षिता सा शास्त्रे स्वकीये अभि तदा सुखेन अधो हरिर्भागवतस्य सेवनात् चित्तं समाज्ञादिः वैष्णवानां दारिद्र्यदुःखध्वरदाहितानां मायापिशाचि परिमर्दितानां संसारसिन्धो परिबाधितानां क्षेमाय वै भागवतं प्रकर्षति शृणुवाच सुखेनोक्तं कदा राज्ञे भोगर्णेन कदा पुनः सुरश्रिये कदा ब्राह्मिश्चिन्ति मे संशयं त्विमं सुदुवाच आकृष्ण निर्गमात् त्रिंशत् सुदुवाच आकृष्ण निर्गमात् 30 वर्षाधिक गदे खलु 300 वर्षाधिकगदे खलु नवविधः नवस्यच्च कदारम्भं सुखार्करोत् परिश्रवणान्त्यच्च खलु वर्षशतत्वये शुद्धशुचौ नवं यं च देण च अगतयत्कदां तस्मादपि खलु प्राप्ते 30 वर्षगदे सदि ओचुरज्जे सिदे पक्षे नवं यं ब्रह्मणसुधाः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ खलु भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारी सन्तकथानकमिदं पिबदातरेण लोके तीर्थपरिशीलन सेवया किं स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमकिलकलस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्यदृढां न वैष्णवानाम् आसारे संसारे विषयविषसङ्गाकुलदीयः क्षणात्तं क्षेमात्तं पिबद सुतकथा क्षणात्तं क्षेमात्तं पिबद सुखकथा तुलसुतां किमत्तं व्यर्थं वो व्रजत कुपदे कुत्सितकदे परिषत्साक्षी यत्श्रवणकथं मुक्तियुक्तिकथने रसप्रवाह संस्थेन श्रीसुखेन हरिता कथा खण्डे संपद्यते येन स वैकुण्ठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति सुखकथादो निर्मलं नास्ति किञ्चित् इव परसुखहेदोः द्वादशस्कन्धसारम् एदां जनयतया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाक्रे दौ सम्यक् विधिकरणात् फलं लभेते यादात्यान्न हि भुवने किमपि असात्यं यादात्यान्न हि भुवने किमपि असात्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम 6 अध्यायः समाप्तमिदं श्रीमद्भागवतमाहात्म्यं हरि ओं तत्सत् श्री हरे नमः श्री हरे नमः गोपिकार्जुनस्मरणं गोविंद गोविंद जय जानकीकान्तस्मरणं जय जय राम आंजनेय स्वामी की जय राम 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 स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमहिषः गोब्राह्मणेभ्यो सोमस्तु नित्यं लोकाः समस्ताः सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय समर्पयामि सीतापदे सीता लक्ष्मण भरत शत्रुघ्न हनुमान समेत श्री रामचंद्र परब्रह्मणे नमः सर्व साधु की जय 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 भागवत देवा जय जय भागवत जय जय भागवत
देवा जय जय भागवत जय जय राधा कृष्ण स्वरूपा जय जय भागवत देवा जय जय भागवत पडुतर मरुभूमौ शरतां पदि पददां प्रतिपदललितं त्वां त्यक्त्वा परमसुखं कुतः देवा जय जय भागवत परमपदे भगवान् भक्त परिपालन गुणवान् कमलभवाय कृपया त्वां निज कमलमुखेन तदो देवा जय जय भागवत नव नव रसपरिदं दिव्यं नारायणमुखकलिदं नलिनासन देवप्रददौ नारदमुनये त्वां देवा जय जय भागवत आलोट्याखिलशास्त्रं भगवान् अनवाप्य मनशान्तिम् आश्लात्यातुलरसन्ते सास्पदम् आनन्तमाभपरं देवा जय जय भागवत निगमान्ततरोर्कलिदं मधुरं निरवत्यपदलसिदं निगमान्ततरोर्कलिदं मधुरं निरवत्यपदलसिदं निगमान्ततरोर्कलिदं मधुरं निरवत्यपदलसिदं निर्गुणनिष्ठोऽभिश्रीशुगो नित्यं पिबति त्वां देवा जय जय भागवत कलिमलहरणं त्वां श्रुत्वा कैवल्यसुखप्रदं कृष्णप्रेमनिमग्नो राजा कृष्णपदाम्बुजमाप देवा जय जय भागवत जय जय भागवत देवा जय जय भागवत जय जय राधा कृष्ण स्वरूपा जय जय भागवत देवा जय जय भागवत श्रीमद् भागवत भगवान की जय। श्री प्रेमेंद्र सद्गुरु महाराज की जय। ब्रह्मश्री सुंदरकुमार स्वामी की जय। सकल साधु मंडली की जय। राम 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 आंजनेय स्वामी की जय। राम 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 ಇದರ ಮಹಾತ್ಮ್ಯ ಪೂರ್ತಿ ಹೇಳಿದೆ. ರಾಮ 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 ಆಂಜನೇಯ ಸ್ವಾಮಿ. ರಾಮ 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 ರಾಮ